अस्य श्रीप्रज्ञाविवर्धनस्तोत्रमन्त्रस्य सनत्कुमारऋषिः स्वामी कार्तिकेयो देवता अनुष्टुप्छन्दः मम सकलविद्यासिद्ध्यर्थं जपे विनियोगः श्रीस्कन्द उवाच योगीशिरोमहासेन कार्तिकेयोग्निनन्दनः स्कन्दकुमारसेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारीषिकिध्वजः तारिकारिरुमापुत्र क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धसारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मगणाधीश पूर्वजो मुक्तिमार्गकरोत् सर्वागमप्रणेता च वाञ्छितार्थः प्रदर्शनः अष्टाविंशतिनामानि मदीयानीति यः पठेत् प्रत्यशं श्रद्धया युक्तो मुको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानुकीर्तनं महाप्रज्ञामवाप्नोति नात्रकार्या विचारिणा इति श्रीप्रज्ञाविवर्धनस्तोत्रं सम्पूर्ण